दशकम् 85 जरासन्धवधവും शिशुपालवधവും ततो मगधभूभृदा चिरनिरोधसङ्क्लेशितम् शताष्टकयुतायुधद्वितयमीश भूमिभृदाम् अनाथशरणाय ते कमपि पूरुषं प्राहिणो दया च दशमागदक्षपणमेव किं भूयसा इयासुरभिमागधं तदनु नारदोदीरिदाद्युधिष्ठिरमघोद्यमादुभयकार्यपर्याकुलः विरुद्धजयिनोध्वरादुभयसिद्धिरित्युद्धवे शशंसुषि निजैः समं पुरमियेधयौधिष्ठिरीम् अशेषदयितायुधे त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन्नहः भक्तदासायितं भवन्दमयि मागधे प्रहितवान् स भीमार्जुनम् गिरिव्रजपुरं गदास्तदनुदेव यूयं त्रयो ययाच समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष्य सह जिष्णुना त्वमभिराजयुत्वा स्थितः अशान्तसमरोथदं विडवपाडनासज्ञया निपात्य जरससुतं पवनजेन निष्पाडितम् विमुच्य नृपदीन्मुदा समनुगृह्य भक्तिं परां दिदेशितगदस्पृहानपि च धर्मगुप्त्यै भुवः व्रजकृषियुधिष्ठिरे तदनु राजसूयाध्वरम् प्रसन्नपृदकी भवत्सकलराजकव्याकुलम् त्वमप्ययि जगत्पदे द्विजपदावने जातिकम् चकर्थ किमु कथ्यते नृपवरस्य भाग्योन्नतिः ततः सवनकर्मणि प्रवरमग्रपूजाविधिं विचार्य सह देववागनुगदः स धर्मात्मजः व्यधत्त भवदे मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द ततः सपदि चेदिपो मुनिनृपेषु तिष्ठत्स्वहो सभाजयदि को जड पशुपदुर्दुरूढं वडुम् इति त्वयि स दुर्वजो विदधिमुद्वमन्नासनादुदापददुदायुतः समपतन्नमुं पाण्डवाः निवार्य निजपक्षगानभिमुखस्य विद्वेषिणस्त्वमेव जहृषे शिरो धनुजधारिणा स्वारिणां जनुस्तृतयलब्धया सततचिन्तया शुद्धधीस्त्वया स परमेकदामधृतयोगिनां दुर्लभाम् ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खलः स तु सुयोधनो धुतमना सपत्नश्रिया मयार्पितसभामुखे स्थलजलप्रमादप्रमीदम् तदा हसितमुत्थितं द्रुपदनन्दना भीमयोरपाङ्गकलया विभो किमपि तावदुजृम्भयन् धरापरनिराकृतौ सपदि नाम बीजं वपन् जनार्दन मरुत्पुरीनिलय पाहि मामामयाद सर्वत्र गोविन्दनाम सङ्कीर्तनम्
गोविन्द गोविन्द